वन्दे वन्दारुमन्दरामिन्दुभूषणनन्दनम् अमन्दानन्दसन्तोह यन्दुरं सिन्दुराननम् षट्वक्त्रकृत्तिगापुत्र षट्चक्रस्तकृपानिधे उद्दिष्टाभीष्टवरद कर्तव्यं लोकरक्षणम् उद्दिष्टोत्तिष्ठ गाङ्गेय उद्दिष्ट श्रुतिसंस्तुत उद्दिष्ट सर्वदेवेश त्रैलोक्यं मङ्गलं गुरु सुप्रभातमस्तु शशिचूडदानुभवाय सुप्रभातमस्तु शरणागतवत्सलाय सुप्रभातमस्तु शरदिन्दुसमाननाय सुप्रभातमस्तु सबरेन्द्र सुधाप्रियाय सुप्रभातमस्तु वसुरशूरकुलान्तकाय सुप्रभातमस्तु समलाभः दिव्यनाम्ने सुप्रभातमस्तु शरशक्तितनूर्धराय सुप्रभातमस्तु शरसम्भव सुप्रभातम् श्रीवेदसूक्तसकलागममन्त्ररूप श्रीकार्तिकेय कमलानन तारकारे श्रीसिन्धुतीरविलसत्सुगुहानिवास श्रीकन्दमादनपते तव सुप्रभातम् षट्कोणमध्यविलसत्प्रणवस्वरूप षड्भावनाशा षडानन षट्किरीट षष्टिव्रतप्रिय सुमङ्गल दिव्यमूर्ते श्रीकन्दमादनपते तव सुप्रभातम् श्रीस्कन्दपुष्करिणिका सुभदोयभूताः श्रीभस्मचित्रमणिभूषितदिव्यगात्राः त्वत्सन्निधौ प्रतिदिनं प्रविशन्ति भक्ताः श्रीकन्दमादनपते तव सुप्रभातम् श्रीकुम्भसम्भव सुगप्रमुखा मुनीन्द्राः श्रीपारिजातकुसुमानि करे गृहीत्वा श्रीपादपद्ममुभयं सदार्चयन्ति श्रीकन्दमादनपते तव सुप्रभातम् श्रीब्रह्मविष्णुसुरनायक देवमुख्या त्वत्पादपद्ममधुरामृतबाणहेतो त्वारे स्थिताः प्रतिदिनं निगमागमग्नाः श्रीकन्दमादनपते तव सुप्रभातम् सर्वार्थसाधक जयन्ति पुरी निवासाः विप्रेन्द्वर्य गणभक्तगणा महन्तः त्वत्सन्निधौ प्रतिदिनं निवसन्ति सर्वे श्रीकन्दमादनपते तव सुप्रभातम् सरसम्भवते करुणा प्रतीदा विधिशङ्कर विष्णुमुगैर्विदिता करुणालवभाग्यदिगश्चिदहो मनुजैः सकलैर्नियतं विनुताः शिवदाता किराश्रुतिताद्भरता भवतः सकलैर्विदिता हि भवान् शुभलाशपलाश सवे प्रथमम् हुतभोजिमुखान्त महो कृतवान् कलितः कलितं कलुषं सकलं सरसम्भवहन्तु महो भगवन् सरजन्म भवान् गतवान् मदिमन् सरदिन्दुसमान मुकाम्बुरुह शिवनिन्दन सुस्वरतो विपुता
तिथिजैरगरूपतरैर्विदुताः त्वदुभास्यरदपुनरप्यमरा भवता सुहिता विहिता नियतम् विधिना भवतस्सि सुता वितिता परदानमदान्ममदा जतितात् प्रणवार्तकृते भवता तु निजवीरवरै सवितीर्यमितः मुनिभिः परिवारितपो भगवन् सपरात्मजया सुरराट्सुदया सहसाननया सह पादिभवान् शिखिवाहन षण्मुख सर्वगुरो शरणागतमाधुरमादिजितं करुणाकरकामतखामहतं सरगाननसम्भवचारुरुचे परिपालयतारकमारगमाम् शरदिन्दुसमानषडाननया सरसीरुहचारुविलोचनया निरुपाधिगया निजबालतया परिपालयतारकमारगमाम् हरसारसमुद्भव हैमवती करपल्लवलालितकं रतनो मुरवैरिविरिञ्च मुदं पुनिते परिपालयतारकमारगमाम् गिरिजासुतसायकभिन्नगिरे सुरसिन्धुतनूजसुवर्णरुचे शिखिवाह शिखावलदेव नमो परिपालयतारकमारगमाम् परितो भव मे पुरतो भव मे पति मे सततं गुहरक्ष समाम् वितराजिषु मे विजयं परितः परिपालयतारकमारगमाम् जय विप्रजनप्रिय वीर नमो जय भक्तपरायण पत्र नमो जय सागविशाखकुमार नमो परिपालयतारकमारगमाम् एकं पक्षत्वयं शक्षत्रिमूर्तिं च चतुर्बलं पञ्चस्कन्दं षष्ठसाहं सप्तत्वपरिपूरितम् अष्टपुष्पं नवाक्षं स दशव्याप्तं महात्पुदम् एवमाति महावृक्षम् आलयन्तं गुहं भजे इत्थं श्रीसुप्रभातं ये पठन्तीह मानवाः ते सर्वे सर्वकामार्थाः प्रयान्ति गुहसन्निधौ वन्दे वन्दारुमन्दरामिन्दुभूषणनन्दनम् अमन्दानन्दसन्तोह यन्दुरं सिन्दुराननम् षट्वक्त्रकृत्तिकापुत्र षट्चक्रस्तकृपानिधे उद्दिष्टाभीष्टवरद कर्तव्यं लोकरक्षणम् उद्दिष्टोत्तिष्ठ गाङ्गेय उद्दिष्ट श्रुतिसंस्तुत उद्दिष्ट सर्वदेवेश त्रैलोक्यं मङ्गलं गुरु सुप्रभातमस्तु शशिचूडदानुभवाय सुप्रभातमस्तु शरणागतवत्सलाय सुप्रभातमस्तु शरदिन्दुसमाननाय सुप्रभातमस्तु सबरेन्द्र सुधाप्रियाय सुप्रभातमस्तु वसुरशूरकुलान्तकाय सुप्रभातमस्तु समलाभः दिव्यनाम्ने सुप्रभातमस्तु शरशक्तितनूर्धराय सुप्रभातमस्तु शरसम्भव सुप्रभातम्
श्रीवेदसूक्तसकलागममन्त्ररूप श्रीकार्तिकेयकमलाननतारकारे श्रीसिन्धुतीरविलसत्सुगुहानिवास श्रीकन्दमादनपते तव सुप्रभातम्। षट्कोणमध्यविलसत्प्रणवस्वरूप षड्भावनाशा षडानन षट्किरीड षष्टिव्रतप्रियसुमङ्गलदिव्यमूर्ते श्रीकन्दमादनपते तव सुप्रभातम्। श्रीस्कन्दपुष्करिणिका सुबदोयभूताः श्रीभस्मचित्रमणिभूषितदिव्यगात्राः त्वत्सन्निधौ प्रतिदिनं प्रविशन्ति भक्ताः श्रीकन्दमादनपते तव सुप्रभातम्। श्रीकुम्भसम्भवसुगप्रमुखा मुनीन्द्राः श्रीपारिजातकुसुमानि करे गृहीत्वा श्रीपादपद्ममुभयं सदार्चयन्ति श्रीकन्दमादनपते तव सुप्रभातम्। श्रीब्रह्मविष्णुसुरनायकदेवमुख्या त्वत्पादपद्ममधुरामृतबाणहेतो त्वारे स्थिताः प्रतिदिनं निगमागमग्नाः श्रीकन्दमादनपते तव सुप्रभातम्। सर्वार्थसाधकजयन्ति पुरीनिवासाः विप्रेन्द्वर्यगणभक्तगणा महन्तः त्वत्सन्निधौ प्रतिदिनं निवसन्ति सर्वे श्रीकन्दमादनपते तव सुप्रभातम्। सरसंभवते करुणाप्रतीदा विधिशङ्करविष्णुमुखैर्विदिता करुणालवभाग्यदिगश्चिदहो मनुजैः सकलैर्नियतं विनुताः शिवदातकिराश्रुतिताद्भरता भवतः सकलैर्विदिता हि भवान् शुभलाशपलाश सवे प्रथमम् हुतभोजिमुखान्त महो कृतवान् कलितः कलितं कलुषं सकलं सरसं भवहन्तु महो भगवन् सरजन्म भवान् गतवान् मदिमन् सरदिन्दु समान मुकाम्बुरुह शिवनिन्दन सुस्वरतो विपुता तिथिजैरगरूपतरैर्विदुताः त्वदुभास्यरद पुनरप्यमरा भवता सुहिता विहिता नियतम् विधिना भवतस्सि सुता वितिता परदानमदान्ममदा जतितात् प्रणवार्थकृते भवता तु निजवीरवरै सवितीर्यमितः मुनिभिः परिवारितपो भगवन् सपरात्मजया सुरराट्सुदया सहसाननया सह पादि भवान् शिखिवाहन षण्मुख सर्वगुरो शरणागतमाधुरमादिजितं करुणाकरकामतखामहतं सरगाननसम्भवचारुरुचे परिपालयतारकमारगमां शरदिन्दुसमानषडाननया सरसीरुहचारुविलोचनया निरुपाधिगया निजबालतया परिपालयतारकमारगमाम् हरसारसमुद्भव हैमवती
करपल्लवलालितकं रतनो मुरवैरिविरिञ्च मुदं पुनिते परिपालयतारकमारकमाम् गिरिजासुतसायकभिन्नगिरे सुरसिन्धुतनूजसुवर्णरुचे शिखिवाहशिखावलदेव नमो परिपालयतारकमारगमाम् परितो भव मे पुरतो भव मे पति मे सततं गुहरक्षस माम् वितराजिषु मे विजयं परितः परिपालयतारकमारगमाम् जय विप्रजनप्रिय वीर नमो जय भक्तपरायण पत्र नमो जय सागविशाखकुमार नमो परिपालयतारकमारगमाम् एकं पक्षत्वयं शक्षत्रिमूर्तिं च चतुर्बलं पञ्चस्कन्दं षष्ठसाहं सप्तत्वपरिपूरितम् अष्टपुष्पं नवाक्षं स दशव्याप्तं महात्पुदम् एवमाति महावृक्षम् आलयन्तं गुहं भजे इत्थं श्रीसुप्रभातं ये पठन्तीह मानवाः ते सर्वे सर्वकामार्थाः प्रयान्ति गुहसन्निधौ वन्दे वन्दारुमन्दरामिन्दुभूषणनन्दनम् अमन्दानन्दसन्तोह यन्दुरं सिन्दुराननम् षट्वक्त्रकृत्तिकापुत्र षट्चक्रस्तकृपानिधे उद्दिष्टाभीष्टवरद कर्तव्यं लोकरक्षणम् उद्दिष्टोत्तिष्ठ गाङ्गेय उद्दिष्ट श्रुतिसंस्तुत उद्दिष्ट सर्वदेवेश त्रैलोक्यं मङ्गलं गुरु सुप्रभातमस्तु शशिचूडदानुभवाय सुप्रभातमस्तु शरणागतवत्सलाय सुप्रभातमस्तु शरदिन्दुसमाननाय सुप्रभातमस्तु सबरेन्द्र सुधाप्रियाय सुप्रभातमस्तु वसुरशूरकुलान्तकाय सुप्रभातमस्तु समलाभः दिव्यनाम्ने सुप्रभातमस्तु शरशक्तितनूर्धराय सुप्रभातमस्तु शरसम्भव सुप्रभातम् श्रीवेदसूक्तसकलागममन्त्ररूप श्रीकार्तिकेय कमलानन तारकारे श्रीसिन्धुतीरविलसत्सुगुहानिवास श्रीकन्दमादनपते तव सुप्रभातम् षट्कोणमध्यविलसत्प्रणवस्वरूप षड्भावनाशा षडानन षट्किरीड षष्टिव्रतप्रिय सुमङ्गल दिव्यमूर्ते श्रीकन्दमादनपते तव सुप्रभातम् श्रीस्कन्दपुष्करिणिका सुबधोय भूताः श्रीभस्मचित्रमणिभूषितदिव्यगात्राः त्वत्सन्निधौ प्रतिदिनं प्रविशन्ति भक्ताः श्रीकन्दमादनपते तव सुप्रभातम् श्रीकुम्भसम्भव सुगप्रमुखा मुनीन्द्राः श्रीपारिजातकुसुमानि करे गृहीत्वा श्रीपादपद्ममुभयं सदार्चयन्ति श्रीकन्दमादनपते तव सुप्रभातम् श्रीब्रह्मविष्णुसुरनायक देवमुख्या त्वत्पादपद्ममधुरामृतबाणहेतो
त्वारे स्थिताः प्रतिदिनं निगमागमग्नाः श्रीकन्दमादनपते तव सुप्रभातम् सर्वार्थसाधकजयन्ति पुरीनिवासाः विप्रेन्द्वर्यगणभक्तगणा महन्तः त्वत्सन्निधौ प्रतिदिनं निवसन्ति सर्वे श्रीकन्दमादनपते तव सुप्रभातम् सरसंभवते करुणा प्रतीदा विधिशङ्कर विष्णुमुगैर्विदिता करुणालवभाग्यदिगश्चिदहो मनुजैः सकलैर्नियतं विनुताः शिवदातकिराश्रुतिताद्भरता भवतः सकलैर्विदिदा हि भवान् शुभलाशपलाश सवे प्रथमम् हुतभोजिमुखान्त महो कृतवान् कलितः कलितं कलुषं सकलं सरसं भवहन्तु महो भगवन् सरजन्म भवान् गतवान् मदिमन् सरदिन्दुसमान मुकाम्बुरुह शिवनिन्दनसुस्वरतो विपुता तिथिजैरगरूपतरैर्विदुताः त्वदुभास्यरद पुनरप्यमरा भवता सुहिता विहिता नियतम् विधिना भवतस्सि सुता वितिता परदानमदान्ममदा जतितात् प्रणवार्थकृते भवता तु निजवीरवरै सवितीर्यमितः मुनिभिः परिवारितपो भगवन् सपरात्मजया सुरराट्सुदया सहसाननया सह पादि भवान् शिखिवाहन षण्मुख सर्वगुरो शरणागतमाधुरमादिजितं करुणाकरकामतखामहतं सरगाननसम्भवचारुरुचे परिपालयतारकमारगमाम् शरदिन्दुसमानषडाननया सरसीरुहचारुविलोचनया निरुपाधिगया निजबालतया परिपालयतारकमारगमाम् हरसारसमुद्भव हैमवती करपल्लवलालितकं रतनो मुरवैरिविरिञ्च मुदं पुनिते परिपालयतारकमारगमाम् गिरिजासुतसायकभिन्नगिरे सुरसिन्धुतनूज सुवर्णरुचे शिखिवाह शिखावलदेव नमो परिपालयतारकमारगमाम् परितो भव मे पुरतो भव मे पति मे सततं गुहरक्षस माम् वितराजिषु मे विजयं परितः परिपालयतारकमारगमाम् जय विप्रजनप्रिय वीर नमो जय भक्तपरायण पत्र नमो जय साग विशाख कुमार नमो परिपालयतारकमारगमाम् एकं पक्षत्वयं शक्षत्रिमूर्तिं च चतुर्बलं पञ्चस्कन्दं षष्ठसाहं सप्तत्वपरिपूरितम् अष्टपुष्पं नवाक्षं स दशव्याप्तं महात्पुदम् एवमाति महावृक्षम् आलयन्तं गुहं भजे इत्थं श्रीसुप्रभातं ये पठन्तीह मानवाः
ते सर्वे सर्वकामार्थाः प्रयान्ति गुहसन्निधौ। विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुह प्रचोदयात्। ॐ
स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्।